हरि ओम नमस्ते गणपतये। तमेव केवलं कर्तासि, तमेव केवलं धर्तासि, तमेव केवलं हर्तासि, तमेव सर्वखर्विदं ब्रह्मासि। त्वं साक्षातात्मासि नित्यं। ऋतं वच्मि सत्यवच्मि, अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुषाणमवशस्यम् अवपश्चातात अवपुरस्तात् अवत्तरातात अवदक्षिणातात अवचोर्ध्वातात अवधरातात सर्वतो मा पाहि पाहि समन्तात्। त्वं वाङ्मय संचरमयाः तस्मानन्दमय स्वं ब्रह्मामयाः। त्वं सच्चिदानन्दः द्वितीयोऽसि, त्वं प्रत्यक्षब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं ततो जायते, सर्वं जगदिदं तत्त्वष्टिष्ठसि, सर्वं जगदिदं त्वयि लयमेषति, सर्वं जगदिदं त्वयि प्रच्येति। त्वं भूमिरापो नलो निलो नमः। त्वं चत्वारवाक्यप्रदाने, त्वं गुणत्रयादितः देहत्रयादितः कालत्रयादितः, त्वं मूलाधारस्थितोऽसि नित्यं। त्वं शक्तित्रयात्मकः, त्वं योगिनो ध्यायति नित्यं। त्वं ब्रह्मा स्व विष्णुः स्व रुद्रः स्वमिन्द्रः स्व अग्निः स्व वायुः स्व सूर्यः स्व चन्द्रमाः स्व ब्रह्मभूर्भुवः सर्वम् गणादिपूर्णमुच्चाय वर्णादि तदनन्तरम् अनुस्वारपरतरः अर्धेन्दुलसेतं तारेण वृद्धम् एतदवमणु सर्वं गकारपूर्वरूपम् अकारमध्यमरूपम् अनुस्वारशान्तरूपं बिन्दुरुत्ररूपं नादसन्दनं सहिता सन्धिः सैषा गणेशविद्याः गणकृषेः निच्छ्रुतं गायत्रीछन्दः गणपतिर्देवता। ॐ गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशं धारिणीं वृतं च वर्णयस्य बिभ्राणं रक्तमौषधजं रक्तं लम्बोदरं शूर्पकर्णं रक्तवासनं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पेषु भूषितं भक्तानुकम्पिनं देवन् जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्याद्यौ प्रकृतिः पुरुषात् ब्रह्मः एवं ध्यायति यो नित्यस्य योगी योगिनवरः। नमो व्रातपतये नमो गणपतये नमो ब्रह्मपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय श्रीविनाशिने शिवसूताय श्रीवरदमूर्तये नमः। ॐ सहना भवतु सहनो भुनक्तु सह वीरं करवावहे तेजस्विनावधीतमस्तु मा विद्विषामावहे। ॐ शान्तिः शान्तिः शान्तिः।